ॐ श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यमच्युतपदाम्बुजयुग्मरुक्मा व्यामोहतस्तदितराणि तृणाय मेने अस्मद्गुरोर्भगवतोऽस्य दयैकसिन्धोः रामानुजस्य चरणौ शरणं प्रपद्ये मातापिता युवतयस्तनया विभूतिः सर्वं यदेव नियमेन मदन्वयानाम् आद्यस्य नः कुलपतेर्वकुलाभिरामं श्रीमत्तदङ्घ्रियुगलं प्रणमामि मूर्ध्ना भूतं सरश्च महदाह्वय भट्टनाथ श्रीभक्तिसारकुलशेखरयोगिवाहान् भक्ताङ्घ्रिरेणुपरकालयतीन्द्रमिश्रान् श्रीमत्पराङ्कुशमुनिं प्रणतोऽस्मि नित्यम् पीतामहस्यापि पितामहाय प्राचेतसा देशफलप्रदाय श्रीभाष्यकारोत्तमदेशिकाय श्रीशैलपूर्णाय नमो नमस्तात्। ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्य द्विरदवक्त्राद्या पारिषद्या परस्यतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीताय पतये नमः रामं लक्ष्मणपूर्वजं रघुवरं सीतापतिं सुन्दरं काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् गोष्पदीकृतवाराशिं मशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे नीलात्मजम् मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मयं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेतु मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव ततः कुमुदषण्डाभो निर्मलो निर्मलस्वयं प्रजगामनमश्चन्द्रो अंशो नीलमिवोदकं ततः कुमुदषण्डाभो निर्मलो निर्मलं स्वयं प्रजगामनमश्चन्द्रो अंशो नीलमिवोदकं साचिव्यमिव कुर्वन् स प्रभया निर्मलप्रभः चन्द्रमा रश्मिभिः सीतैः श्रीशिवे पवनात्मजं सददर्श ततः सीतां पूर्णचन्द्रनिवारणां शोकभारैर्निवन्यस्तां भारैर्नावमिवाम्भसि दिरुक्षमाणो वैदेहीं हनुमान् मारुतात्मजः सददर्शविदूरस्था राक्षसीर्घोरदर्शनः एकाक्षीमेककर्णाञ्च कर्णप्रावरणां तदा अकर्णां शङ्कुकर्णां च मस्तकोच्छ्वासनासिकाम् अतिकायोत्तमाङ्गीं च तनुदीर्घशिरोधरां त्वस्तकेशीं तदा केशीं केशकम्बलधारिणीं लम्बकर्णललाटां च लम्बोदरपयोधरां लम्बोष्ठीं शुभकोष्ठीं च लम्बस्वां लम्बजानुकां
ह्रस्वदीर्घां तदा कुब्जां विकटां हनुमान् विकटां वामनां तदा करालां भुग्नवक्त्राञ्च पिङ्गाक्षीं विकृताननां विकृता पिङ्गला काली हि क्रोधना कलहप्रियाः कालायसमहासालकूटमुद्गरधारिणीः वराहमृगशार्दूलमहिषाजशिवामुखीः गजोष्ठहयवादीश्च गजोष्ठहयपादीश्च निकातशिरसोपराः एकहस्तैकपादाश्च शिखकर्ण्यस्वकर्णिकाः गोकर्णीर्हस्तिकर्णीश्च हरिकर्णीस्तदा पराः अनासा अतिनासाश्च तीर्यन्नासा विनाशिकाः गजसन्निभनासाश्च ललाटोच्छ्वासनासिकाः अस्तिपादामभमहापादा गोपादा पादचूलिकाः अतिमात्रशिरोग्रीवा अतिमात्रकुशोदरी अतिमात्रास्य नेत्राश्च दीर्घजिह्वानकास्तदा अजामुखीर्हस्तिमुखीर्गोमुखीः सुकरीमुखीः अयोष्टकरवक्त्राश्च राक्षसीर्घोरदर्शनाः शूलमुद्गरहस्ताश्च क्रोधनाः कलहप्रियाः कराला धूम्रकेशीश्च राक्षसीर्विकृताननाः पिबन्ते सततं पानं सदा मांससुराप्रियाः मांसशोणितदिग्धाङ्गीर्मांसशोणितभोजनाः तातदर्शकपिश्रेष्ठो रोमहर्षणदर्शनाः स्कन्दवन्तमुपासीनाः परिवार्य वनस्पतिं तस्यादस्ताच्च तां देवीं देवपुत्रीमनिन्दितां लक्षयामास लक्ष्मीवान् हनुमान् जनकात्मजां निष्प्रभां शोकसन्तप्तां मलसङ्कुलमूर्धजां क्षीणपुण्यां च्युतां भूमौ तारान्निपतितामिव चारित्रव्यपदेशाढ्यां भर्तृदर्शनदुर्गतां भूषणैरुत्तमैर्हीनां भर्तृवात्सल्यभूषणां राक्षसाधिपसमृद्धां बन्धुभिश्च विनाकृतां वियूतां सिंहसमृद्धां बद्धाङ्गजवधूमिव चन्द्ररेखां पयोदान्ते शारदाब्द्रैरिवावृतां क्लिष्टरूपामसंस्पर्शादमुक्तामिव वल्लकीं सीतां भर्तृवशे युक्तामयुक्तां राक्षसीवशे अशोकवनिका मध्ये शोकसागरमाप्लुतां ताभिः परिवृतां तत्र सग्रहामिव रोहिणीं ददर्श हनुमान् देवीं लतामकुसुमामिव सामलेन च दिग्धाङ्गी वपुषा चाप्यलङ्कृता मृणालीपङ्कदिग्देव विभाति न विभाति च मलिनेन तु वस्त्रेण परिक्लिष्टेन भामिनीं संवृतां मृगशावाक्षीं ददर्श हनुमान् कपिः तां देवीं दीनवदनामदीनां भर्तृतेजसां रक्षितां स्वेन शीलेन सीतामशितलोचनां तां दृष्ट्वा हनुमां सीता मृगशावनिवेक्षणां मृगकन्यामिव त्रस्तां वीक्षमाणां समन्ततः दहन्तीमिव निःश्वासैर्वृक्षान् पल्लवधारिणः सङ्घातमिव शोकानां दुःखस्योर्मिविवोक्तितां तां क्षमां सुविभक्ताङ्गीं विनाभरणशोभिनीं प्रहर्षमतुलं लेभे मारुतिप्रेक्ष्यमैथिलीं हर्षजानि च सोऽश्रूणि तां दृष्ट्वा मतिरेक्षणां मुमोच हनुमांस्तत्र नमश्चक्रे च राघवं नमस्कृत्वा स रामाय लक्ष्मणाय च वीर्यवान् सीतादर्शनसमृष्टो हनुमान् संवृतोऽभवत्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे सप्तदशः सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्।
त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव तदा विप्रेक्षमाणस्य वनं पुष्पितपादपं विचिन्वतश्च वैदेहीं किञ्चिच्चेषा निशा भवतु षडङ्गवेदविदुषां क्रतुप्रवरयाजिनां शुश्रावब्रह्मघोषां च विरात्रे ब्रह्मरक्षसाम् अन्धमङ्गलवादित्रैः शब्दैः श्रोत्रमनोहरैः प्राबुध्यत महाबाहुर्दिशग्रीवो महाबलः विबुध्यतु यदा कालं राक्षसेन्द्रप्रतापवान् स्रस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयत् पृशन्युक्तस्तस्याञ्च वेदनेन मदनेन मदोत्कटः न सतं राक्षसकामं शशाकात्मनि गूहितं न सतं राक्षसकामं शशाकात्मनि गूहितुं स सर्वाभरणैर्युक्तो बिभ्रच्छ्रियमनुत्तमां तान्नगैर्बहुभिर्जुष्टां सर्वपुष्पफलोपगैः वृतां पुष्करिणीभिश्च नानापुष्पोपशोभितां सदा मदैश्च विहगैर्विचित्रां परमाद्भुतां येहा मृगैश्च विविधैर्जुष्टां दृष्टिमनोहरैः विधि सम्प्रेक्ष्यमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णां फलैः प्रपतितैर्वृताम् अशोकवनिकामेव प्राविशत् सन्ततद्रुमाम् अङ्गनाशतमात्रं तु तं व्रजन्तमनुव्रजत् ममेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः दीपिका काञ्चनीकाश्चिज्जुगृस्तत्र योषितः वालव्यजनहस्ताश्च तालवृन्तानि चापराः काञ्चनैरपि भृङ्गारैर्जह्रुः सलिलमग्रतः मण्डलाघ्रान् वृषेंश्चैव गृह्यान्या पृष्ठतो ययुः काचिद्रत्नमयीं स्थालीं पूर्णां पानस्य भामिनीं दक्षिणेनैव तदा जग्राहपाणिनां राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो मयौ निद्रामदपरीताक्षौ रावणस्योत्तमा स्त्रियः अनुजग्मुप्रतिवीरं गणं विद्युल्लता इव व्याविद्धहारकेयूराः समामुदितवर्णकाः समाकलितकेशान्ताः सस्वेदवदनास्तदा घोर्नन्त्यो मदशेषेण निद्रया च सुबाननाः स्वेदक्लिष्टाङ्गकुसुमाः सुमाल्याकुलमोद्दजाः प्रयान्तन्नैऋतपतिं नार्यो मदिरलोचनाः बहुमानाच्च कामाच्च प्रियभार्यास्तमन्वयुः स च कामपराधीनः पतिस्तासां महाबलः सीतासक्तमना मन्दो मन्दाञ्चितगतिर्बभौ ततः काञ्चीनिनादं च नूपुराणां च निःस्वनं शुश्राव परमस्त्रीणां स कविर्मारुतात्मजः तं च प्रतिमकर्माणमचिन्त्य बलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमान् कपिः दीपिकाभिरनेकाभिः समन्तादवभासितं गन्धतैलावसिक्ताभिर्ध्रियमाणाभिरग्रतः कामदर्पमदैर्युक्तं जह्मताम्रायते क्षणं समक्षमिव कन्दर्पमपविद्दशरासनं मदितामृतफेनाभमरजो वस्त्रमुत्तमं सलीलमनुकर्षन्तं विमुक्तं सक्तमङ्गदे तं पत्रविटपे लीनः पत्रपुष्पगणावृतः समीपमिव सङ्क्रान्तं निध्यातुमुपचक्रमे अवेक्षमाणस्तु ततो ददर्श कपिकुञ्जरः रूपयौवनसम्पन्ना रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महायशः
तन्मृगद्विजसङ्गुष्टं प्रविष्टप्रमदावनम् क्षीबो विचित्राभरणः शङ्कुकर्णो महाबलः तेन विस्रवसः पुत्रः सदृष्टो राक्षसाधिपः वृतः ताराभिरिव चन्द्रमाः तन्ददर्श महातेजास्तेजोवन्तं महाकपिः रावणोऽयं महाबाहुरिति सञ्चिन्त्य वानरः अवप्लुतो महातेजा हनुमान् मारुतात्मजः सदाप्युग्रतेजाः सन्निर्दूतस्तस्य तेजसा पत्रगुह्यां तरे तक्तो हनुमान् संवृतो भवतु सतामसितकेशान्तां शुश्रोणीं संहतस्तनीं दिदृक्षुरसितापाङ्गामुपावर्तत रावणः सतामसितकेशान्तां शुश्रोणीं संहतस्तनीं दिदृक्षुरसितापाङ्गामुपावर्तत रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 18 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं तस्मिन्नेव ततः काले राजपुत्री त्वनिन्दिता रूपयौवनसम्पन्नं भूषणोत्तमभूषितं ततो दृष्ट्वैव वैदेही रावणं राक्षसाधिपं प्रावेपतपरारोहा प्रभाते कदलीयथा अच्छाद्योदरमारुभ्यां बाहुभ्यां च पयोधरौ उपविष्टा विशालाक्षी रुदन्ती वरवर्णिनी दशग्रीवस्तु वैदेहीं रक्षितां राक्षसीगणैः ददर्श सीतां दुःखार्तान्नावं सन्नामिवार्णवे अयं वृतायामासीनां धरण्यां संसितौ व्रतां छिन्नां प्रपतितां भूमौ शाकामिव वनस्पतेः मलमण्डनचित्राङ्गीं मण्डनार्हाममण्डितां मृणालीपङ्कदिग्देव विभाति न विभाति च समीपं राजसिंहस्य रामस्य विदितात्मनः सङ्कल्पहयसंयुक्तैर्यान्तीमिव मनोरथैः शुष्यन्तीं रुदतीमेकां ध्यानशोकपरायणां दुःखस्यान्तमपश्यन्तीं रामां राममनुव्रतां वेष्टमानां तदाविष्टां पन्नगेन्द्रवधूमिव धूप्यमानां ग्रहेणेव रोहिणीं धूमकेतुना वृत्तशैलकुले जातामाचारवति माचारवति धार्मिके पुनः संस्कारमापन्नां जातामिव च दुष्कुले अभूतेनापवादेन कीर्तिन्निपतितामिव अम्नाया नाम योगेन विद्यां प्रसिद्धिलामिव सन्नाविव महाकीर्तिं श्रद्धामिव विमानितां प्रज्ञामिव परीक्षीणामाशां प्रतिहतामिव आयतीमिव विद्वस्तामाज्ञां प्रतिहतामिव दीप्तामिव दिशङ्काले पूजामपहृतामिव पद्मिनीमिव विद्वस्तां हतशूराञ्च मूविव प्रभामिव तवोद्वस्तामुपक्षीणामिवापगां वेदीमिव परामृष्टां शान्तामग्निशिखामिव पौर्णमासीमिव निशां राहुग्रन्थेस्तु मण्डलाम् उत्कृष्टवर्णकमलां वित्रासितविहङ्गमाम् अस्तिहस्तपरामृष्टामाकुलां पद्मिनीमिव
पतिशोकातुरां शुष्कां नदीं विस्रावितामिव परया मृजया हीनां कृष्णपक्षनिशामिव सुकुमारीं सुजाताङ्गीं रत्नगर्भगृहोचितां तप्यमानाविवोष्णेन मृणालीमचिरोद्धृतां गृहीतामालितां स्तम्भे यूदपेन विना कृतां निःश्वसन्तीं सुदुःखार्तां गजराजवधूमिव एकया दीर्घया वेण्या शोभमानामयत्नतः नीलया नीरदापाये वनराज्यामहीमिव उपवासेन शोकेन ध्यानेन च भयेन च परीक्षीणां कृशां दीनामल्पाहारां तपोधनाम् आयाचमानां दुःखार्तां प्राञ्जलिं देवतामिव भावेन रघुमुख्यस्य दशग्रीवपराभवम् समीक्षमाणां रुदतीमनिन्दितां सुपक्ष्मतां रायतशुक्ललोचनाम् अनुव्रतां राममतीव मैथिलीं प्रलोभयामास वदाय रावणः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 19 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। सतां पतिव्रतां दीनां निरानन्दां तपस्विनीं साकारैर्मधुरैर्वाक्यैर्न्यदर्शयत रावणः मां दृष्ट्वा नागनासो रुगूहमानास्तनोदरम् अदर्शनमिवात्मानं भयान्नेतुं त्वमिच्छसि कामये त्वां विशालाक्षि बहुमन्यस्व माप्रिये सर्वाङ्गगुणसम्पन्ने सर्वलोकमनोहरे नेह केचिन्मनुष्या वा राक्षसाः कामरूपिणः व्यपसर्पतु ते सीता भयं मत्तः समुत्थितं स्वधर्मो रक्षसां वीरु सर्वदैव न संशयः गमनं वा परस्त्रीणां हरणं सम्प्रमध्य वा एवं चैतदकामां तु न त्वां प्रक्ष्यामि मैथिलीं कामं कामशरीरे मे यदा कामं प्रवर्तताम् देवि नेह वयं कार्यं मयि विश्वसिः प्रिये प्रणयस्व च तत्त्वेन मयैवं भूस्सोकलालसा एकवेणीधराशय्या ध्यानं मलिनमम्बरम् अस्थानेऽप्युपवासश्च नैतान्यौपैकानि ते विचित्राणि च माल्यानि चन्दनान्यगुरुगरूणि च विविधानि च वासां च दिव्यान्याभरणानि च महार्षाणि च पानानि शयनान्यासनानि च गृहीतन्नृत्तं च वाद्यं च लभं मां प्राप्य मैथिली श्रीरत्नमसिमैवं भूः कुरु गात्रेषु भूषणं मां प्राप्य हि कदन्नु स्यात् त्वमनर्हासु विग्रहे यदन्ते चारुसञ्जातं यौवनं यतिवर्तते यदतीतं पुनर्नैति स्रोतस्येग्रमपामिव तां कृत्वोपरतो मन्ये रूपकर्ता स विश्वसृकु न हि रूपोपमा त्वन्या तवास्ति शुभदर्शने त्वां समासाद्य वैदेहि रूपयौवनशालिनीं कं पुमानतिवर्तेत साक्षादपि पितामहः यद्यत् पश्यामि ते गात्रं सीतां सुसदृशाननीं तस्मिन् पृथुश्रोणि चक्षुर्मम निबध्यते भवमैथिली भार्या मे मोहमेनं विसर्जय बह्वीनामुत्तमस्त्रीणामाहृतानामि ततस्ततः सर्वासामेव भद्रन्ते ममाग्रमहिषी भव लोकेभ्यो यानि रत्नानि सम्प्रमद्याहृतानि वै तानि मे भीरु सर्वाणि राज्यं चैतदहं च ते विजित्य पृथिवीं सर्वां नानानगरमालिनीं जनकाय प्रदास्यामि तव हेतोर्विलासिनीं
नेह पश्यामि लोकेऽन्यं यो मे प्रतिबलो भवेत् पश्य मे सुमहाद्वीर्यमप्रतिद्वन्द्वमाहवे असकृत्संयुगे भग्ना मया विमृतितध्वजाः असक्ता प्रत्यनीकेषु स्थातुं मम सुरासुराः इच्छया क्रियतामद्य प्रतिकर्म तवोत्तमम् सप्रभान्यवसंयत्तां तवाङ्गे भूषणानि च साधु पश्यामि ते रूपं संयुक्तं प्रतिकर्माभिसंयुक्ता दाक्षिण्येन वरानने भुक्ष्वभोगान् यदा कामं पिबभिरुरमस्व च यदेष्टं च प्रयच्छत्वं पृथिवीं वादनानि च रमस्व मयि विस्त्रब्धा दृष्टमाज्ञापयस्व च मत्प्रसादाल्ललन्त्याश्च ललन्तां बान्धवास्तव बुद्धिं ममानुपश्यत्वं श्रियं भद्रे यशश्च मे किं करिष्यसि रामेण सुभगे श्रीरवाससा निक्षिप्तविजयो रामो गतश्रीर्वनगोचरः प्रतिष्ठिण्डिलशायी सशङ्के जीवति वा न वा न हि वैदेहि रामस्त्वां द्रष्टुं वाप्युपलप्स्यते पुरो बलाकैरसितैर्मेघैर्ज्योत्स्नामिवावृतां न चापि मम हस्तात् त्वां प्राप्तुमर्हति राघवः हिरण्यकशपुः कीर्तिमिन्द्रहस्तगतामिव चारुस्मिते चारुदति चारुनेत्रे विलासिनी मनोहरसि मे भीरुसुपर्णपन्नगं यदा क्लिष्टकौशेयवसनां तन्वीमप्यनलङ्कृतां त्वां दृष्ट्वा स्वेषु दारेषु रतिर्नोपलभाम्यहम् अन्तःपुरनिवासिन्यः श्रियः सर्वगुणान्विताः यावन्त्यो मम सर्वासामैश्वर्यं कुरु जानकी मम ह्यसितकेशान्ते त्रैलोक्यप्रवरा स्त्रियः तास्त्वां परिचरिष्यन्ति श्रियमप्सरसो यथा यानि वै श्रवणे शुभ्रुरत्नानि च धनानि च तानि लोकां च शुश्रोणि मां च भुक्ष्व यदा सुखं न रामस्तपसा देवि न बलेन न विक्रमे न बलेन न विक्रमैः न धनेन मया तुल्यस्तेजसा यशसापि वा प्रिबविहरवरमस्व भुक्ष्वभोगान् धननिचयं प्रदिशामि मेदिनीं च मयि ललने यदा सुखत्वं त्वयि च समेत्य ललन्तु बान्धवास्ते कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहारमया सह भीरुकाननानि कुसुमिततरुजालसन्ततानि भ्रमरयुतानि समुद्रतीरजानि कनकविमलहारभूषिताङ्गी विहरमया सह भीरुकाननानि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 20 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम् तस्य तद्वचनं श्रुत्वा सीता रौद्रस्य रक्षसः आर्तादीनस्वरादीनं प्रत्युवाच शनैर्वचः दुःखार्ता रुदती सीता वेपमाना तपस्विनी चिन्तयन्ती वरारोहा पतिमेव पतिव्रता तृणमन्तरतः कृत्वा प्रत्युवाच तु सुस्मिता निवर्तय मनोमत्तः स्वजने क्रियतां मनः न मां प्रार्थयितुं युक्तं सुसिद्धिमिव पापकृतुम् अकार्यन्न मया कार्यमेकपस्न्या विगर्हितं कुलं सम्प्राप्तया पुण्यं कुले महति जातया एवमुक्त्वा तु वैदेही रावणन्तं यशस्विनी राक्षसं पृष्ठतः कृत्वा भूयो वचनमब्रवीत् नाहमौपैः इकी भार्या परभार्या सती तव
साधु धर्ममवेक्षस्व साधु साधु व्रतञ्चर यदा तव तदान्येषां धारा रक्ष्या निशाचर आत्मानमपमां कृत्वा स्वेषु दारेषु रम्यताम् अतुष्टं स्वेषु दारेषु चपलं चलितेन्द्रियम् नयन्ति निकृतिप्रज्ञं परदारा पराभवम् यः सन्तो न वा सन्ति सतो वा नानुवर्तसे तदा हि विपरीता ते बुद्धिराचारवर्जिता वशो मिथ्या प्रणीतात्मा पत्यमुक्तं विचक्षणैः राक्षसानाम भावायत्वं वा न प्रतिपद्यसे अकृतात्मानमासाद्य राजानमनये रतम् समृद्धानि विनश्यन्ति राष्ट्राणि नगराणि च तयेयं त्वां समासाद्य लङ्कारत्नौघसङ्कुला अपराधात्तवैकश्च न चिरात् विनशिष्यति स्वकृतैर्हन्यमानस्य रावणादीर्घदर्शिनः अभिनन्दन्ति भूतानि विनाशे पापकर्मणः एवं त्वां पापकर्माणं वक्ष्यन्ति निकृता जनाः दृष्टैतद्व्यसनं प्राप्तो रौद्र इत्येव हर्षिताः शक्या लोभयितुं नाहमैश्वर्येण धनेन वा अनन्या राघवेनाहं भास्करेण प्रभायताम् उपदाय भुजं तस्य लोकनाथस्य सत्कृतम् कथन्नामोषदास्यामि भुजमन्यस्य कस्यचितो अहमौपयिकी भार्या तस्यैव वसुधापतेः प्रतस्ना तस्य धीरस्य विद्येव विदितात्मनः साधु रावणरामेण मां समानय दुःखितां वने वासितया सार्धं करेण्येव गजाधिपं मित्रमौपयिकं कर्तुं रामस्थानं परीप्सतां वदञ्चानिच्छता घोरं त्वयासौ पुरुषर्षभः विदितः स हि धर्मज्ञः शरणागतवत्सलः तेन मैत्री भवतु ते यदि जीवितुमिच्छसि प्रसादयस्वत्वं चैनं शरणागतवत्सलं माञ्चास्मै प्रयतो भूत्वा निर्यातयितुमर्हसि एवं हि ते भवेस्वस्ति सम्प्रदाय रघुत्तमे अन्यदा त्वं हि कुर्वाणो मदं प्राप्स्यसि रावणां वज्रयेद्वज्रमुत्सृष्टं वज्रयेदन्तकश्चिरं त्वद्विदं तु न संक्रुद्धो लोकनाथः स राघवः रामस्य धनुषः शब्दं श्रोष्यसि त्वं महास्वनं शतक्रतुविसृष्टस्य निर्घोषमशनेरिव इह शीघ्रं सुपर्वाणो ज्वलितास्या इवोरगाः इषवो निपतिष्यन्ति रामलक्ष्मणाः रक्षांसि परिनिघ्नन्तः पूर्यामस्यां समन्ततः असम्पातं करिष्यन्ति पतन्तः कङ्कवाससः राक्षसेन्द्रमहासर्पान् स रामगरुडो महान् उद्धरिष्यति वेगेन वैनतेययोरगान् अपनेष्यति मां भर्ता त्वत्तः शीघ्रमरन्दमः असुरेभ्यः श्रियं दीप्तां विष्णुस्त्रिभुरिवक्रमैः जनस्थाने हतस्थाने निहते रक्षसां बले असक्तेन त्वया रक्षः कृतमेतदसाधु वै आश्रमन्तु तयो शून्यं प्रविश्य नरसिंहयोः गोचरं गतयोर्भ्रात्रोरपनीता त्वया धमां न हि गन्धमुपाघ्राय रामलक्ष्मणयोस्त्वया शक्यं सन्दर्शने स्थातुं सुनाशार्दूलमयोरिव शक्यं सन्दर्शने स्थातुं सुनाशार्दूलयोरिव तस्य ते विग्रहेताभ्यां युगग्रहणमस्थिरं वृत्तस्येवेन्द्रबाहुभ्यां बाहुरेकस्य निग्रहः क्षिप्रं तव सनादो मे रामः सौमित्रिणा सह तोयमल्पमिदादित्यः प्राणानादास्यते शरैः गिरिं कुम्भेरस्य गतो दवालयं सभां गतो वा वरुणस्य राज्ञः
असंशयं दासधरेर्न मोक्षसे महाद्रुमकालहतोऽसनेरिव गिरिं कुम्भेरस्य गतो दवालयं सभाङ्गतो वा वरुणस्य राज्ञः असंशयं दासरथेर्न मोक्षसे महाद्रुमकाल अतोऽसनेरिव इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 21 सर्गः। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा हनुमन्यत्नमास्थाय दुःखक्षयकरो भव। सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शिनां। सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां। यदा यदा सान्त्ययिता वस्य स्त्रीणां तथा तथा यथा यदा प्रियं वक्ता परिभूतस्तथा तथा सन्नियच्छति मे क्रोधं त्वयि कामः समुत्थितः। ध्रुवतो मार्गमासाद्य हयानिवसुसारथिः वामकामो मनुष्याणां यस्मिन् किल निबध्यते जने तस्मिन् त्वनुक्रोशः स्नेहश्च किल जायते। एतस्मात् कारणान्न त्वां घातयामि वरानने वदार्हामवमर्मणार्हां विद्या प्रव्रजिते रतां। परुषाणीह वाक्यानि यानि यानि ब्रवीषि मां तेषु तेषु वदो युक्तस्तव मैथिलिदारुणः। एवमुक्त्वा तु वैदेहीं रावणो राक्षसाधिपः क्रोधसंरम्भसंयुक्तः सीतामुत्तरमब्रवीत्। द्वौ मासौ रक्षितौ यो वदिस्ते मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनि। ऊर्ध्वन्द्वाभ्यां तु मासाभ्यां भर्तारं मामनिच्छति मम त्वां प्रातराशार्धमालभन्ते महानसे। तां तर्ज्यमाणां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं देवगन्धर्वकन्यास्ता विषेदुर्विकृते क्षणाः। ओष्ठप्रकावैरपरावक्त्रैर्नेत्रैस्तदा पराः सीतामाश्वासयामाशुस्तर्जितां तेन रक्षसां। ताभिरश्वासिता सीता रावणं रक्षसाधिपम्। उवाचात्महितं वाक्यं वृत्तसौण्डीर्यगर्वितं नूनन्न ते जनः कश्चिदश्चिनिःश्रेयसे स्थितः। निवारयति यो न त्वां कर्मणोऽस्मात् विगर्हितात्। मां हि धर्मात्मनः पत्नीं शशीमिव शशीपतेः त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः। राक्षसादमरामस्य भार्याममित तेजसः उक्तवानसि यच्चापं क्व गस्तस्य मोक्ष्यसे। यदा प्लुप्तश्च मातङ्गः शशश्च सहितो वने तदा धीरितवद्रामस्त्वं नीचशशवत् स्मृतः। सत्त्वमिक्ष्वाकुनादं वै क्षिपन्निह न लज्जसे चक्षुषोर्विषयं तस्य न तावदुपगच्छति। इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले क्षितौ न पतिते कस्मान्मामनार्यनिरीक्षतः। तस्य धर्मात्मनः पत्नीं स्नुषां दशरथस्य च कथं व्याहरतो मान्ते न जिह्वा व्यवशीर्यते। असन्देशात्तु रामस्य तपस्सश्चानुपालनात् न त्वां कुर्मि दशग्रीवभस्मभस्मार्हतेजसा। नापहर्तुमहं शक्या तस्या रामस्य धीमतः। विधिस्तव वदार्थाय विहितो नात्र संशयः। सूरेण दनदभ्रात्रा बलैः समुदितेन च अपोह्य रामं कस्माद्दिदारचौर्यं त्वया कृतं। सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः
विवृत्य नयने क्रूरे जानकीमन्ववैक्षत नीलजीमूतसङ्कासो महाभुजशिरोधरः सिंहसत्त्वगतिः श्रीमान् दीप्तजिह्वाग्रलोचनः चलाग्रमुकुटप्रांशुश्चित्रमाल्यानुलेपनः रक्तमाल्याम्बरधरस्तप्ताङ्गदविभूषणः श्रोणीसूत्रेण महता मेचकेन सुसंवृतः अमृतोत्पादनद्देन भुजगेनेव मन्धरः द्वाभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः सुषुभे चलसङ्काचः शृङ्गाभ्यामिव मन्दरः तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः रक्तपल्लवपुष्पाभ्यामशोकाभ्यामिवाचलः सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान् श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः अवेक्षमाणो वैदेहीं कोपसंरक्तलोचनः उवाच रावणः सीतां भुजङ्गयवनिःश्वसन् अनयेनाभिसम्पन्नमर्दहीनमनुव्रते नाशयाम्यहमद्य त्वां सूर्यः सन्ध्यामिवौजसा युक्त्युक्त्वा मैथिलीं राजा रावणः शत्रुरावणः सन्दिदेश ततः सर्वा राक्षसैर्घोरदर्शनाः एकाक्षीमेककर्णाञ्च कर्णप्रावरणान् तथा गोकर्णीं हस्तिकर्णीं च लम्बकर्णीमकर्णिकाम् अस्तिपाद्यस्वपाद्यौ च गोपदीं पादशूलिकाम् एकाक्षीमेकपादीं च पृदुपादीमपादिकाम् अतिमात्रशिरोग्रीवामतिमात्रकुचोदरीम् अतिमात्रास्य नेत्राञ्च दीर्घजिह्वामजिह्विकाम् अनासिकां सिंहमुखीं गोमुखीं शोकरीमुखीं यदा मद्वशतां वशगा सीता क्षिप्रं भवति जानकीं तदा कुरुतराक्षस्यः सर्वाः क्षिप्रं समेत्य च प्रतिलोमानुलोमैश्च सामदानादिभेदनैः आवर्जयत वैदेहीं दण्डस्योद्यमनेन च इति प्रतिसमादिश्य राक्षसेन्द्रः पुनः पुनः काममन्युपरीतात्मा जानकीं पर्यतर्जयतु उपगम्य ततः क्षिप्रं राक्षसे धान्यमालिनीं परिसज्वदशग्रीवमिदं वचनमब्रवीतु मया क्रीडमहाराज सीतया किं तवानया विवर्णया कृपणया मानुष्या राक्षसेश्वरः नूनमस्या महाराजन दिव्यान् भोगसत्तमानं विददात्यमरश्रेष्ठः तव बाहुबलार्जितान् अकामां काममानस्य शैरमुपतप्यते यच्यन्तीं काममानस्य प्रीतिर्भवति शोभनाम् एवमुक्तस्तु राक्षस्या सुमत्क्षिप्तस्ततो बलीम् प्रहसन्मेघसङ्कासो राक्षसः संयवर्तत प्रस्थितः सदशग्रीवः कम्पयन्निव मेदिनीं ज्वलद्भास्करवर्णाभं प्रविवेश निवेशनं देवगन्धर्वकन्याश्च नागकन्याश्च सर्वतः परिवार्य दशग्रीवं विविशुस्तद्गृहोत्तमम् समैथिलीं धर्मपरामवस्थितां समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिवस्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव प्रविवेश्म भास्वरं समैथिलीं धर्मपरामवस्थितां प्रवेपमानां परिवस्य रावणः विहाय सीतां मदनेन मोहितः स्वमेव वेश्म प्रविवेश भास्वरम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 22 सर्गः। आपदामपहत्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भवाम्
युत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः युत्युक्त्वा मैथिलीं राजा रावणशत्रुरावणः सन्दिश्य च ततः सर्वा राक्षसीर्निर्जगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपस्ताः सीतां समभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्य क्रोधमूर्च्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन् पौलस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्यात्वं सीतेने बहुमन्यसे ततस्त्वेकजटा नाम राक्षसी वाक्यमब्रवीतुम् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीं प्रजापतीनां षण्णान्तु चतुर्दो ह्यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तु तेजस्वी महर्षिर्मानसस्तुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षि रावणशत्रुरावणः पश्यत्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गि वाक्यं किं नानुमन्यसे ततो हरिजटा नाम राक्षसी वाक्यमब्रवीतुं विवर्त्य नयने कोपान्मज्जारसदृशे क्षणां येन देवास्त्रयस्त्रिंशद्देवराजश्च निर्जिताः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि ततस्तु प्रगसा नाम राक्षसी क्रोधमूर्च्छिता भस्ययन्ती तदा घोरमिदं वचनमब्रवीतुं वीर्योऽस्यक्तस्य सूर्यस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्यात्तं किन्न लप्स्यसे प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासाञ्च महाभागां त्वामुपैष्यति रावणः समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीतुम् असकृद्देवता युद्धे नागगन्धर्वदानवाः निर्जिताः समरे येन सते पार्श्वमुपागतः तस्य सर्वसमुद्रस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्यात्तन्नेच्छसे धमां ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीतुं यस्य सूर्यो न तपति भीतो यस्य च मारुतः न वाति चाशितापाङ्गे किं त्वं तस्य न तिष्ठसि पुष्पं वृष्टिं च तरुवो मुमुचुर्यस्य वै भयातुं शैलाश्च शुभ्रोपानीयं जलदाश्च यदेच्छति तस्य नैऋतराजस्य राजराजस्य भामिनीं किं त्वन्न कुरुषे बुद्धिं भार्यार्दे रावणस्य हि साधु ते सत्त्वतो देवि कथितं साधु भामिनीं गृहाण सुस्मिते वाक्यमन्यदा न भविष्यसि साधु ते तत्त्वतो देवि कथितं साधु भामिनीं गृहाण सुस्मिते वाक्यमन्यथा न भविष्यसि इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे त्रयोविंशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्थाय दुःखक्षयकरो भव ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषाणार्य ऊचुस्तां वाक्यमप्रियं ततः सीतामुपागम्य राक्षस्यो विकृताननाः परुषं परुषाणार्य ऊचुस्तां वाक्यमप्रियं
किं त्वमन्तःपुरे सीते सर्वभूतमनोहरे महार्हशयनोपेते नवासमनुमन्यसे मानुषी मानुषस्यैव भार्या तं बहुमन्यसे प्रत्याहरमनोरामान्नत्वं जातु भविष्यसि त्रैलोक्यवसुभोक्तारं रावणं राक्षसेश्वरं भर्तारमुपसङ्गं यविहारस्व यदा सुखं मानुषी मानुषं तन्तुं राममिच्छसि शोभने राज्याद्भ्रष्टमस्यदार्धं विक्लवं त्वमनिन्दिते राक्षसीनां वच श्रुत्वा सीता पद्मनिवेक्षणां नेत्राभ्यामश्रुपूर्णाभ्यामितं वचनमब्रवीतुं यदिदं लोकविद्दिष्टं विद्विष्टं मुदाहस्रदसङ्कथः नैतन्मनसि वाक्यं मे किल्बिषं प्रतिभाति वः न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं खादतमां सर्वा न करिष्यामि वो वचः दीनो वा राज्यहीनो वा यो मे भर्ता स मे गुरुः तन्नित्यमनुरक्तास्मि यदा सूर्यं सुवच्छलां यदा शशी महाभागा शक्रं समुपतिष्ठति अरुन्धती वसिष्ठं च रोहिणी शशिनं यदा लोपामुद्रा यदा गस्त्वं सुकन्याच्यवनं यदा सावित्री सत्यवन्तश्च कपिलं श्रीमती यथा सौदासं मदयन्तीव केशिनी सगरं यथा नैषदं दमयन्तीव भैमीपतिमनुव्रता तदाहमिक्ष्वाकुवरं रामं पतिमनुव्रतां सीताया वचनं श्रुत्वा राक्षस्य क्रोधमुचिताः वर्तयन्ति स्म परुषैर्वाक्यैरावनचोदिताः अवलीनः स निर्वाक्यो हनुमान् शिंशुपाद्रुमे सीतां सन्तर्जयन्तीस्ताम् राक्षसीरहृणोत्कपिः तामभिक्रम्य संक्रुद्धा वेपमानां समन्ततः वृषं संलिलिकुर्दीप्तान् प्रलम्बान् दशनच्छदान् ऊषुश्च परमक्रुद्धाः प्रगृह्यासु परस्वदान् नेयमर्हति भर्तारं रावणं राक्षसाधिपम् संवस्यमाना भीमाभिराक्षसेभिर्वराननां सा बाष्पमुपवर्जन्ति शिंशुपां तामुपागमतु ततस्तां शिंशुपां सीता राक्षसेभिः समावृताम् अभिगम्य विशालाक्षी तस्थौ शोकपरिप्लुतां तां कृशां दीनवदनां मलिनां वरधारिणीं चक्रिरे सीतां राक्षस्यस्तां समन्ततः ततस्तां विनता नाम राक्षसी भीमदर्शनाम् अब्रवीत् कुपिताकारा कराला निर्नतोदरीं सीते पर्याप्तमेतावद्वर्तुस्नेहनिदर्शितः सर्वत्रातिकृतं भद्रे व्यसनायोपकल्पते परितुष्टास्मि भद्रन्ते मानुषस्ते कृतो विधिः ममापि तु वचः पद्यं ब्रुवन्त्या कुरु मैथिलीं रावणं भज भर्तारं सर्वरक्षसां विक्रान्तं रूपवन्तं च सुरेशमिव वासवं दक्षिणं त्यागशीलं च सर्वस्य प्रियदर्शनं मानुषं कृपणं रामं त्यक्त्वा रावणमाश्रयां दिव्याङ्गरागा वैदेही दिव्याभरणभूषिताम् अद्य प्रभृति सर्वेषां लोकानामीश्वरी भवाम् अग्ने स्वाहा यदा देवी शशिवेन्द्रस्य शोभने किं ते रावणवैदेहि कृपणेन गतायुषाम् एतदुक्तं च मे वाक्यं यदि त्वन्न करिष्यसि अस्मिन् मुहूर्ते सर्वास्त्वां भक्षयिष्यामहे वयम् अन्या तु विकटा नाम लम्बमानपयोधरा
अब्रवीत् कुपिता सीता मुष्टिमुद्यम्य गर्जति बहून्यप्रियरूपाणि वचनानि सुदुर्मते अनुक्रोशान् मृदुत्वाच्च सोडानि तव मैथिली न च न कुरुषे वाक्यं हितङ्कालपुरःसरम् आनीतासि समुद्रस्य पारमन्यै दुरासदम् रावणान्तःपुरं घोरं प्रविष्टा चासि मैथिली रावणस्य गृहे रुद्धामस्माभिस्तु सुरक्षितां न त्वां सक्तः परित्रातुमपि साक्षात् पुरन्दरः कुरुष्व हितवादिन्या वचनं मम मैथिलीम् अलमश्रुप्रपातेन त्यज शोकमनर्दकम् भुजप्रीतिं प्रहर्षञ्च त्यजैतान्नित्यदैन्यतां सीते राक्षसराजेन सह क्रीडयदा सुखम् जानासि हि यदा भीरुस्त्रीणां यौवनमध्रुवम् यावन्न ते व्यतिक्रामेत्तावत् सुखमहाप्लुहि उद्यानानि च रम्यानि पर्वतोपवनानि च सह राक्षसराजेन शरत्वं मदिरेक्षणे स्त्रीसहस्राणि ते सप्तां वशे स्थास्यन्ति सुन्दरी रावणं भज भर्तारं सर्वरक्षसाम् उत्पाट्य वा ते हृदयं भक्षयिष्यामि मैथिली यदि मे व्याहृतं वाक्यं न यदावत् करिष्यसि ततश्चण्डोदरी नाम राक्षसी क्रोधमूर्च्छिता भ्रामयन्ती महच्चूलमिदं वचनमब्रवीत् इमां हरिणलोलाक्षीं त्रासोत्कम्पिपयोदरां रावणेन हृतां दृष्ट्वा दौर्हृदो मे महानभूत् यत्कृत्प्लेहमदोत्पीडं हृदयं च सबन्धनम् अन्त्राण्यपि तदा शीर्षं खादेयमिति मे मतिः ततस्तु प्रगसा नाम राक्षसी वाक्यमब्रवीत् कण्ठमस्यानृशंसायाः पीडयाम किमास्यते निवेद्यतां ततो राज्ञे मानुषी सा मृतेतिह नात्र कश्चन सन्देहः कादतेति स वक्ष्यति ततस्त्वजामुखी नाम राक्षसी वाक्यमब्रवीत् विशस्ये मां ततः सर्वाः समां कुरुत पीडुकान् विभजाम ततः सर्वा विवादो मे न रोचते पेयमानीयतां क्षिप्रं लेह्यमुच्चावचं बहुः ततः सोऽर्पणका नाम राक्षसी वाक्यमब्रवीत् अजामुख्या यदुक्तं हि तदेव मम रोचते सुराचानीयतां क्षिप्रं सर्वलोकविनाशिनीं मानुषं मांसमास्वाद्य नृत्यामोदनिकुम्भिलाम् एवं संवस्यमाना सा सीता सुरसुतोपमां राक्षसेभिः सुघोराभिर्धैर्यमुत्सृज्य रोदिति एवं संवस्यमाना सा सीता सुरसुतोपमां राक्षसेभिः सुघोराभिर्धैर्यमुत्सृज्य रोदिति इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे चतुर्विंशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमां हनुमन्यत्नमास्थाय दुःखक्षयकरो भवां तदा तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनाम सौम्यानां रुरोधजनकात्मजां तदां तासां वदन्तीनां परुषं दारुणं बहु राक्षसीनाम सौम्यानां रुरोधजनकात्मजां एवमुक्त्वा तु वैदेही राक्षसी विर्मनस्विनीम् उवाच परमत्वस्ता बाष्पगद्गदया गिरां न मानुषी राक्षसस्य भार्या भवितुमर्हति कामं कादतमां सर्वा न करिष्यामि वो वचः सा राक्षसी मध्यगता सीता सुरसुतोपमां न शर्मलेवे दुःखार्ता रावणेन च तज्जिता
वेपतेस्मादिकं सीता विशन्ति वाङ्गमात्मनः वने यूदपरिभ्रष्टा मृगीकोकैरिवार्दिता सात्वशोकस्य विपुलां स्याकामालम्ब्य पुष्पितां चिन्तयामास शोकेन भर्तारं भग्नमानसा सा स्नापयन्ती विपुलौ स्तनौ नेत्रजलस्रवैः चिन्तयन्ती न शोकस्य तदान्तमधिगच्छति सा वेपमाना पतिता प्रभाते कदलीयधां राक्षसीनां भयत्रस्ता विषण्णवदना भवतु तस्याः सा दीर्घविपुला वेपन्त्या सीतया तदा ददृशे कम्पिनी वेणी व्यालीव परिसर्पति सा निःश्वसन्ती दुर्गार्ता शोकोपहतचेतनाम् अत्ताव्यसृजदस्रोणिमैथिली विललापः आरामेति च दुःखार्ताः पुनर्लक्ष्मणेति च आश्वश्रु मम कौसल्ये आसुमित्रेति भामिनी लोकप्रवादः सत्योऽहं पण्डितैः समुदाहृतः अकाले दुर्लभो मृत्युः स्त्रिया वा पुरुषस्य वा यत्राहमेवं क्रूराभिः राक्षसीभिर्हार्दिता जीवामि हीना रामेण मुहूर्तमपि दुःखिता येषाल्पपुण्या कृपणा विनशिष्याम्यनाथवतु समुद्रमध्ये नौ पूर्णा वायुवेगैरिवाहता भर्तारं तव पश्यन्ति राक्षसी वशमागता सीदामि खलु शोकेन कूलन्तो यहतं यदा तं पद्मदलपत्राक्षं सिंहविक्रान्तगामिनं धन्या पश्यन्ति मे नादं कृतज्ञं प्रियनादिनं सर्वदा तेन हीनाय रामेण विदितात्मना तीक्ष्णं विषमिवास्वाद्य दुर्लभं मम जीवितं कीदृशन्तु मया पापं पुरा जन्मान्तरे कृतं येनेदं प्राप्यते दुःखं मया घोरं सुदारुणं जीवितं त्यक्तुमिच्छामि शोकेन महता वृता राक्षसेभिश्च रक्ष्यन्त्या रामो नासाध्यते मया दिगस्तु खलु मानुष्यं दिगस्तु परवस्यतां न शक्यं यत्परित्यक्तुमात्मच्छन्देन जीवितं दिगस्तु खलु मानुष्यं दिगस्तु परवस्यतां न शक्यं यत्परित्यक्तुमात्मच्छन्देन जीवितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे पञ्चविंशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव एवमेतत्पुरावृत्तम् आख्यानं भद्रवस्तुवः प्रव्याहरत विस्रब्धं बलं विष्णो प्रवर्धताम् लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषामिन्दीवरस्यामो हृदये सुप्रतिष्ठितः काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भया कावेरी वर्धतां काले काले वर्षतु वासवः श्रीरङ्गनाथो जयतु श्रीरङ्गश्रीश्च वर्धतां स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः गोब्राह्मणेभ्यो सुमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गुबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व पुरुषोत्तमः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यः सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि। श्री
रघुनन्दनपरब्रह्मणे नमः।